वक्रतुण्डमहाकाय सूर्यकोटी समप्रभ निर्विघ्नम् कुरु मे देव सर्वकार्येषु सर्वदा गुरुब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरु साक्षात गुह साक्षात्ब्र तस्म श्रीगुरव नम शंभोज सारदा वदना सर्वदा सर्वदास्मा సన్నిధి సన్నిధి గణపతియే నమ సద్గురవే నమ శ్రీమహా సరస్వతి మూక మూకపంచసీ మనం ఆర్యాశతకం చెప్పుకుంటూ ఉన్నామమ్మా అయితే నేటి పారాయణ పరంగా మనం నలభై ఆరవ శ్లోకం నుంచి అరవయవ శ్లోకం వరకు చెప్పుకోవడానికి ప్రయత్నం చేద్దామమ్మా ముందుగా ధ్యానం చేసుకుందామా అమ్మవారి శ్రీ విద్యా పరిపూర్ణ మేరు శిఖరే బిందుకోణే స్థిత వాగీసమస్తూ మంచే శివకారకే कामक्षी करुणा रसर्णवमईं कामेश्वर अंकस्थितं कामतां चिन्मय काम श्री ब्रह्म विद्यां भजे श्री मातृने नमः ॐ नमः शिवाय परण आरम्भించుకుందామా కుండిలి కుమారి కుటిలే చెండి చర చర సవిత్రీచాముండే గుణనిగుహారిణి గుహయే guru murte tvam namami kamakshi भिदा कृतिर्जिदा अचिदा कृतिरपि चिदाकृतिर्मातः अनहं ता त्वमहन्त भ्रमयसि कामाक्षि शस्वती विश्वम् शिव समम् श्रीकामाक्षि कटाक्षिताः पुरुषाः क्षिपिनं भवनममित्रम् मित्रं, मित्रं लोष्टं च युवति बिम्बोष्टम् कामिनि कामेश्वरि कामपीठमध्यगते कामदुघा भव कमले कामकले कामकोटिकामाक्षी मध्ये हृदयं मध्ये निटलं मध्ये शिरोऽपि वास्तव्यां चण्डकरशक्रकार्मुकचन्द्रसमाभां नमामि कामाक्षीम् अधिकाञ्चिकेळिलोलैः अखिलागमयन्त्रतन्त्रमन्त्रमयैः अतिशीतं मम हृदयम् विषमशरद्रोहि जीवनोपयैः नन्दति मम हृदि काचन मन्दिरयन्ती निरन्तरं काञ्चीम् इन्दुरविमण्डलकुचा बिन्दुवियन्नादपरिणता तरुणी शम्पालतासवरुणं सम्पादयितिं भवज्वरचिकित्सां लिम्पामि मनसि किञ्चन कम्पातटरोहि सिद्धभैषज्यम् अनुमितकुचकाठिन्याम् अधिवक्षः पीठमङ्गजन्मरिपोः अनन्ददां भजेताम् आनङ्गब्रह्म तत्त्वबोधिशिरम् ऐक्षिषिपाशां कुशधर हस्तान्तां विस्मयार्हवृत्तान्ताम् अधिकाञ्ची निगमवाचाम् सिद्धान्तं शूलपाणिशुद्धान्तम् आहितविलासभङ्गीम् आब्रह्मस्तं बशिल्पकल्पनया आश्रितकाञ्चीमतुलाम् आद्यां विस्फूर्तिमाद्रिये विद्याम् कोऽपि जटिलदुर्गति सो कोऽपि स्मरति यः क्षणम् भवतीम् एको भवति स जन्तुः लोकोत्तरकीर्तिरेव कामाक्षी पञ्चदशवर्णरूपम् कञ्चन काञ्ची विहारधौरेयम् वञ्चशरीयम् शिम्भोः वञ्चन वैदग्ध्यमूलमवलम्बे परिणतवतीम् चतुर्धा पदवीम् सुधियाम् समेत्य सौघम्निम् पञ्चाशदर्णकल्पितपदशिल्पां तां नमामि कामाक्षीम् आदिक्षन् मम गुरुराः आदिक्षान्ताक्षरात्मिकां विद्यां स्वादिष्टचापदण्डां निर्दिष्टमेव कामपीर्थगताम् వరకు మనం నలభై ఆరు నుంచి అరవైవ శ్లోకం వరకు చెప్పుకున్నామమ్మా తదుపరి అరవై ఒకటవ శ్లోకం నుంచి డెబ్బై ఐదవ శ్లోకం వరకు చెప్పుకోవడానికి ప్రయత్నం చేద్దాం శ్రీమాత్రే నమ ఓం నమ శివాయ సద్గురవే నమ సర్వే జనా సుఖినో సమస్త సన్మంగళాన్ని సంతు లోకా సమస్త సుఖినో జయ శ్రీరామ్